अथ दशमः सर्गः ऋष्यशृङ्गस्याङ्गदेशानयनप्रकारः सुमन्त्रोश्चोदितो राज्ञा प्रोवाचेदं वचस्तदा यथास्य शृङ्गस्तान्वितो येनोपायेन मन्त्रिभिः तन्मे निगदितं सर्वं शृणु मे मन्त्रिभिः सह रोमपादामुवाचेदं सहामात्यः पुरोहितः उपायो निरपायो यामस्माभिरभिचिन्तितः ऋष्यशृङ्गो वनचरस्तप्तः स्वाध्यायतय तत्परः अनभिघ्नः स नारीणां विषयाणां सुखस्य च इन्द्रियार्थैरभिमतैः नरचित्तप्रमाथिभिः पुरमानाययिष्यामः क्षिप्रं चाद्यावसीयतां गणिकास्तत्र गच्छन्तो रूपवत्यः स्वलङ्कृताः प्रलोभ्या विविधोपायैः आनेष्यन्तीह सत्कृताः श्रुत्वा तथेति राजा च प्रत्युवाच पुरोहितो मन्त्रिणश्च तथा चक्रुश्च ते तदा वारमुख्यास्तु तच्छ्रुत्वा वनं प्रविविशुर्महत् आश्रमस्याविदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने ऋषिपुत्रस्य धीरस्य नित्यमाश्रमवासिनः पितुः सा नित्यसन्तुष्टो नातिचक्राम चाश्रमात् न तेनाजन्म प्रभृति दृष्टपूर्वं तपस्विना स्त्री वा पुमान् वा पुयश्चान्यत् सर्वं नगरराष्ट्रजं ततः कदाचित्तं देशं माजगामायधृच्छया विभाण्डकसुतस्तत्र तश्चापश्यद्वराङ्गनाः ताश्चित्रवेषः प्रमदा गायन्त्यो मधुरस्वरैः ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् कस्त्वं किं वर्तसे ब्रह्मन् जातुमिच्छामहे वयम् एकस्त्वं विजने घोरे वने चरसि शंसनः अदृष्टरूपास्तान्तेन काम्यरूपा वने स्त्रियः हार्दस्तस्यामतिर्जाता ह्याख्यातुं पितरं स्वकं पिता विभाण्डकोऽस्माकं तस्माहं सुत औरसः ऋष्यशृङ्ग इति ख्यातं नाम कर्म च मे भुवि इहाश्रमपदेऽस्माकं समीपे शुभदर्शनाः करिष्येवोऽत्र पूजां वै सर्वेषां विधिपूर्वकं ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै तदाश्रमपदं द्रष्टुं जग्मुः सर्वाश्च तेन ताः आगतानां ततः पूजां ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यम् इदमूलमिदं फलं प्रतिगृह्यतु तां पूजां सर्वा एव समुत्सुकाः ऋषिभिर्तास्तु शीघ्रं त्या गमनाय मतिं ददुः अस्माकमपि मुख्यानि फलानि मानि वै द्विज गृहाणा प्रतिभद्रं ते भक्षयस्व च माचिरं ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै भक्ष्यांशा विविधान् शुभान् तानि चास्वद्य तेजस्वी फलानीति स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिना आपृच्छ्य च तथा विप्रं व्रताचर्यां निवेद्य च गच्छन्ति स्मापदे शास्ता भीतास्तस्य पितुः स्त्रियः गतासु तासु सर्वासु काश्यपस्यात्मजो द्विजः अस्वस्था हृदयश्चासीत् दुःखाश्च परिवर्तते ततोपरेध्युस्तं देशं माजगामास वीर्यवान् विभाण्डकसुतः श्रीमान् मनसा चिन्तयन्मुहुः मनोज्ञा यत्र ता दृष्टा वारमुख्या स्वलङ्कृताः दृष्ट्वैव च तदा विप्रं आयन्तं हृष्टमानसाः उपसृत्य ततः सर्वास्तास्तामूचुरितमं वचः एह्याश्रमपदं सौम्या ह्यस्माकामिति चाब्रुवन् चित्राण्यत्र बहूनि स्युन्मूलानि च फलानि च तत्राप्येषा विधिः श्रीमान् विशेषेण भविष्यति श्रुत्वा तो वचनं तासां सर्वासां
हृदयङ्गमं गमनायामतिं चक्रे तं च निन्युस्तदा स्त्रियः तत्रा जानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्षा सहसा देवो जगता प्रह्लादयंस्तदा वर्षेणैवागतं विप्रं विषयं स्वं नराधिपः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान्मा विप्रं मन्युराविशेत् अन्तःपुरं प्रविश्यास्मै कन्यां दत्त्वा यथाविधि शान्तेन मनसा राजा हर्षमवापसः एवं सान्यवसस्तत्र सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजाः शान्ताया सह भार्यया ऋष्यशृङ्गो महातेजाः शान्ताया सह भार्यया। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे ऋष्यशृङ्गस्याङ्गदेशानयनप्रकारो नाम दशमः सर्गः। अत एकादशः सर्गः ऋष्यशृङ्गस्यायोध्याप्रवेशः। भूय एव हि राजेन्द्र शृणु मे वचनं हितं यथा सा देवप्रवरः कथायामेवमब्रवीत् इक्ष्वाकूणां कुले जातो भविष्यति सुधार्मिकः राजा दशरथो नाम श्रीमान् सत्यप्रतिश्रवः अङ्गराजेन सख्यं च तस्य राज्ञो भविष्यति कन्या चास्या महाभागा शान्ता नाम भविष्यति पुत्रस्तो सोऽङ्गराजस्य रोमपाद इति श्रुतः तं सा राजा दशरथो गमिष्यामीति महायशाः अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् आहरेता त्वया ज्ञप्तः सन्तानार्थं कुलस्य च श्रुत्वा राज्ञोऽथ तद्वाक्यं मनसापि विचिन्त्य च प्रदास्यते पुत्रवन्तं शान्ता भर्तारमात्मवान् प्रतिगृह्य च तं विप्रं स राजा विगतज्वरः आहरिष्यति तं यज्ञं प्रहृष्टेनान्तरात्मना तं च राजा दशरथो यष्ठकामः कृताञ्जलिः ऋष्यशृङ्गं द्विजश्रेष्ठं वरयिष्यति धर्मवित् यज्ञार्थं प्रसवार्थं च स्वर्गार्थं च नरेश्वरः लभते च सतं कामं द्विजमुख्या द्विशाम्पतिः पुत्राश्चास्या भविष्यन्ति चत्वारो मितविक्रमाः वंशप्रतिष्ठानकराः सर्वलोकेषु विश्रुताः एवं सा देवप्रवरः पूर्वं कथितवान् कथां सनत्कुमारो भगवान् पुरा देवयुगे प्रभुः सत्त्वं पुरुषशार्दूलातमानय सुसत्कृतं स्वयमेव महाराजा गत्वा सबलवान् वाहनः सुमन्त्रस्यावच श्रुत्वा हृष्टो दशरथोऽभवत् अनुमान्यावसिष्ठं च सूतवाक्यं निशम्य च सान्तःपुरः सहाम्यात्यः प्रययो यत्र सद्विजः वनानि सरितश्चैव व्यतिक्रम्य शनैः शनैः अभिचक्राम तं देशं यत्र वै मुनिपुङ्गवः आसाद्यतं द्विजश्रेष्ठं रोमपादासमीपकं ऋषिपुत्रं ददर्शार्धो दीप्यमानमिवानलं ततो राजा यथा न्यायं पूजां चक्रे विशेषतः सखित्वार्तस्य वैराग्नः प्रहृष्टेनान्तरात्मना रोमपादेन चाख्यातं ऋषिपुत्राय धीमते सख्यं सम्बन्धकं चैवा तदा तं प्रत्यपूजयत् एवं सुसत्कृतस्थेन सहोश्वित्वा नरर्षभः सप्ताष्टादिवसान् राजानामिदमब्रवीत् शान्ता तव सुता राजन् सह भर्ता विशाम्पते मदीयं नगरं यातु कार्यं हि महदुद्यतं तथेति राजा संश्रुत्यागमनं तस्य धीमतः उवाचा वचनं विप्रं गच्छत्वं सह भार्यया ऋषिपुत्रः प्रतिश्रुत्या तथेत्याह नृपं तदा स नृपेणाभ्यनुज्ञातः प्रययौ सह भार्यया तावन्योन्याञ्जलिं कृत्वा स्नेहात् संश्लिष्य चोरसा ननन्दतुर्दशरथो रोमपादश्च वीर्यवान् तथा सुहृदमापृच्छ्यात् प्रस्थितो रघुनन्दनः
पौरेभ्यः प्रेषयामासा दूतान् वै शीघ्रगामिनः क्रियतां नगरं सर्वं क्षिप्रमेवास्वलङ्कृतं दूषितं सिक्तसंवृष्टं पताकाभिरलङ्कृतं ततः प्ररष्टा पौरास्ते श्रुत्वा राजनमागतम् तथा चक्रुश्च तत्सर्वं राज्ञा यत्प्रेषितं ततः स्वलङ्कृतं राजा नगरं प्रविवेशः शङ्खदुन्दुभिर्घोषैः पुरस्कृत्य द्विजर्षभं ततः प्रमुदिताः सर्वे दृष्ट्वा तं नागराद्विजं प्रवेश्यमानं सत्कृत्या नरेन्द्रेणेन्द्रकर्मणा यथा दिवि सुरेन्द्रेण सहस्राक्षेण काश्यपम् अन्तःपुरं प्रवेश्यैनं पूजां कृत्वा विधानतः कृतकृत्यमिवात्मानं मेने तस्योपवाहनात् अन्तःपुरस्त्रियः सर्वा शान्ता दृष्ट्वा तदागताम् सह भर्ता विशालाक्षीं प्रीत्यानन्दमुपागमन् पूज्यमाना च ताभिः सा राज्ञा चैव विशेषतः उवासा तत्र सुखिता किञ्चित्कालं सहर्त्विजा पूज्यमाना च ताभिः सा राज्ञा चैव विशेषतः उवासा तत्र सुखिता कञ्चित्कालं सहर्त्विजा। तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्या बालकाण्डे ऋष्यशृङ्गस्य अयोध्याप्रवेशो नाम 11 सर्गः तद्12 सर्गः अश्वमेधसंभारः। ततः काले बहुतिथे कस्मिंश्चित् सुमनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टं मनोभवत् ततः प्रसाद्य शिरसा तं विप्रं देववर्णिनं यज्ञार्थं वरयामासा सन्तानार्थं कुलस्य च तथेति च स राजानामुवाचा च सुसुत्कृतः सम्भरा सम्भ्रियन्तां ते तरगश्च विमुच्यतां सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां ततो नृपो ब्रवीद्वाक्यं सुमन्त्रं मन्त्रिसत्तमं सुमन्त्रावाहय क्षिप्रं ऋत्विजो बहु ब्रह्मवादिनः सुयज्ञं वामदेवं च जाबालीमथ काश्यपम् पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः स नाम समानायत् तान् सर्वान् समर्थान् वेदपारगान् तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितं युक्तं श्रक्ष्णं वचनमब्रवीत् मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखं तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि चाप्यहं ततः साध्विति तद्वाक्यं ब्राह्मणः प्रत्यपूजयन् वसिष्ठा प्रमुखाः सर्वे पार्थिवस्य मुखाच्युतं ऋष्यशृङ्गापुरोगाश्च प्रत्योचुर्नृपतिं तदा सम्भारा सम्भ्रियन्तां ते तुरगश्च विमुच्यतान् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां सर्वथा प्राप्स्यसे पुत्रां चतुरोमितविक्रमान् यस्य ते धार्मिकी बुद्धिरियं पुत्रार्थमागता ततः प्रीतो भवद्राजा श्रुत्वा तद्विजसभाषितम् अमात्यांश्चाब्रवीद् राजा हर्षेणेदं शुभाक्षरं सम्भारा सम्भ्रियन्तां मे गुरूणां वचनादिह समर्थाधिष्ठितश्चाश्वाः सोपाध्यायो विमुच्यतां सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां शान्तयश्चाभिवर्धन्तां यथा कल्पं यथाविधि शक्यः कर्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे छिद्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसाः विघ्नितस्या हि यज्ञस्य सद्यः कर्ता विनश्यति तदथ्याविधिपूर्वं मे क्रतुरेषा समाप्यते तथा विधानं क्रियतां समर्थाः करणेष्विह तथेति च ततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यं यथा ज्ञप्तामकुर्वत ततो द्विजास्ते धर्मज्ञामनस्तुवान्
पार्थिवर्षभम् अनुज्ञातस्ततः सर्वे पुनर्जग्मुर्यथागतं गतेष्वथा द्विजाग्रेशो मन्त्रिणस्तान्नराधिपः विसर्जयित्वा स्वं वेश्मा प्रविवेशा महाद्युतिः गतेष्वथ द्विजाग्रेशो मन्त्रिणस्तान्नराधिपः विसर्जयित्वा स्वं वेश्मा प्रविवेशा महाद्युतिः तत्सर्वम् ओम तत्सदित्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे अश्वमेध संभारो नाम 12 सर्गः।